अहं मम मित्रस्य गृहं गच्छामि। हरि ओम्। एषः मम मित्रम्। एतस्य नाम बड्डी। पश्यन्तु सः किं करोति। सर्वदा सः निद्रावस्थायां भवति। बहु अलसः अस्ति। सर्वदा सः खादितुम् इच्छति, विश्रान्तिं स्वीकर्तुम् इच्छति, निद्रां कर्तुम् इच्छति। पठने श्रद्धा एव नास्ति। एतस्मिन् परिवर्तनम् आनेतुं बहु प्रयत्नं कृतवान्। लाभः एव नास्ति। एतस्य कोपः आगतः। अहम् इतः पलायनं करोमि, नो चेत् एषः मां तर्जयति।